माँ श्री 105 अनंतमती माता जी की, आरिका संघ की, मोक्ष मार्गस्य नेतारं भित्तारं कर्म। भैया पढ़ने दो, पढ़ो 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 भैया। मोक्ष मार्गस्य नेतारं भित्तारं कर्म भूभृतां ज्ञातारं विश्वतत्त्वानां वंदे तद्गुणलब्धये। सम्यक दर्शन ज्ञान चारित्राणि मोक्ष मार्गः तत्त्वा श्रद्धानं सम्यक दर्शनं तन्निसर्गादधिगमाद्वा जीवाजीवाश्रव संवर्णिजरा मोक्षास्तत्त्वं नाम स्थापना द्रव्य भावतस्तन्यासा प्रमाणनयैरधिगमा निर्देश स्वामित्व साधनाधिकरण स्थिति विधानता सत्संख्या चेत स्पर्शन कालांतर भावाल्प बहुतैष मति श्रुतावधि मना पर्याय केवलानि ज्ञानम तत्प्रमाणे आद्य परोक्षम प्रत्यक्ष मन्यत मति स्मृति संज्ञा चिंता भिनीभूत इत्यनर्थांतरम तदिंद्रियानिंद्रिय निमित्तम अवग्रहे हावाय धारणा बहु बहु विक्षिप्राणि श्रुतानुक्त ध्रुवाणां सेत्राणाम अर्थस्य व्यंजनस्यावग्रह न चक्षुरनेन्द्रियाभ्यां श्रुतं मति पूर्वं द्वैनिक द्वादशभेदं भव प्रत्ययो वधिर्देव नारकाणां क्षयोपशम निमित्ता षड् विकल्पाशेषाणां ऋजु विपुलमति मना पर्याय विशुद्ध प्रतिपाताभ्यां तद्विशेषा विशुद्धि क्षेत्र स्वामी विषयेभ्यो वधि मना पर्यायो मति श्रुतयो निबंधो द्रव्येष्व सर्व पर्यायेषु रूपेष्वदे तदनंत भागे मना पर्यस्य सर्वद्रव्य पर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदे कस्मिन्ना चतुर्भ्यः मति श्रुतयोर्निबंधो मति श्रुतावध्यो विपर्यस्य साधस्तुरविशेषात् द्रक्षोपलब्धिरुन्मतवत् नैगम संग्रह व्यवहार अर्जु सूत्र शब्द समभिरूढ़ैवं भूतनया इति मोक्षशास्त्रे तत्त्वासूत्रे प्रथमो अध्याय। नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे प्रथम अध्याय अर्घ्यम निरूपामिति स्वाहा। औपशमिक छायकौ भावौ मिश्रस्य जीवस्य स्वातत्त्वमौदयिक पारिणामिकौ च द्विनवाष्टादशैकविंशति त्रिभेद यथाक्रमं सम्यक् चारित्रे ज्ञान दर्शन दान लाभ भोगो भोग वीर्याणि च ज्ञानाज्ञान दर्शन लब्धयश्चतुस्त्रि त्रि पंच भेदा सम्यक् चारित्र संयमा संयमाश्च गति कषाय लिंग मिथ्या दर्शना ज्ञान संयता सिद्ध लेश्याश्च चतुश्चतुस्त्रे कै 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 षड् भेदा जी भव्य भव्यत्वानि च उपयोगो लक्षणं साधु विधोष्ट चतुर्भेदा संसारिणो मुक्ता सा मनस्का मनस्काः संसारिणस्त्रस्थावरः पृथिव्यप्तेजो वायु वनस्पत्या स्थावरः द्वीन्द्रियादयस्त्रशा पंचेन्द्रियाणि द्विविधानि निर्वृत्त्युपकरणे द्रव्येन्द्रियं लब्धयोपयोगौ भावेन्द्रियं स्पर्शन रसन घ्राण चक्षुश्रोत्राणि स्पर्श रस गंध वर्ण शब्दास्तदर्धा शुद्धमन्द्रिय वनस्पत्यन्तानामेकं क्रमे पीपीलिका भ्रमर मनुष्यादीनामेकैक वृद्धानि संगिना सा मनस्काः विग्रहगतौ कर्मयोगा अनुश्रेणिगति अविग्रह जीवस्य विग्रहवती च संसारिणा प्राक् चतुर्भ्यः एक समया विग्रह एकम द्वौ त्रीन् वानाहारका सम्मूर्छन गर्भोपादा जन्म सचित शीत संवृता क्षेत्रा मिश्राश्चैक्षस्तद्युन्यः जरायु जाण्डज पोतनां गर्भा एक देवनारकाणामुपादा शेषाणां सम्मूर्छनम् औदारिक वैक्रियकाहारक तैजस कर्मणानि शरीराणि परम परम सूक्ष्मं प्रदेशतो शङ्खे गुणं प्राक् तेजसात् अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदे कस्मिन्न चतुर्भ्यः निरोभोगमन्त्यं गर्भसमूषणजमाद्यम् औपादिकं वैक्रियकं लब्धिप्रत्ययं च तैजस्मपि शुभं विशुद्धिमव्यघाति चाहारकं प्रमत्त सहितस्यैव नरक सम्मूर्छनो नपुंसकानि न देवा शेषास्त्री वेदा औपादिक चर्मोत्तम देह शंखे वर्षायुषो नपवर्त्यायुष इति तत्त्वासूत्रे द्वितीय अध्याय। नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे द्वितीय अध्याय अर्घ्यम निरूपामिति स्वाहा। रत्न शर्करा बालुका पंक धूम तमो महात्मा प्रभा भूमियो घनाम्बु वाताकाश प्रतिष्ठा सप्तादोधा ताशु त्रिंशत् पंचविंशति पंच दश दश त्रि पंचोनैक नरक सत्सहस्राणि पंच चैव यथाक्रमं नारका नित्या शुभतर लेश्या परिणाम दे वेदना विक्रिया परस्परो दीर्घ दुःखा संक्लिष्टा शिरो दीर्घ दुःखास प्राक् चतुर्थ्या तेष्वेक त्रिसप्तदश सप्तदश द्वाविंशति त्रयस्त्रिंशत् सागरोपमा सत्त्वानां परास्थिति जम्बूदीप लवणोदादया शुभ नामानुदीप समुद्र द्विर्द्विर विष्कम्बा पूर्व पूर्व परिक्षेपणो वल्याकृत्य तन्मध्ये नावृवृत्तो योजन सत्सहस्र विष्कम्बो जम्बूदीप भरत हेमवत हरि विदेह रम्यक हैरन्वत ऐरावत वर्षा क्षेत्राणि तद्विभाजना पूर्वापरायता हिमवन महाहिमद निषद नील रुक्मी शिखरिणो वर्षधर पर्वता। हेमार्जुन तपने वैडूर्य रजत हेमया मणि विचित्र पाशा उपरिमूल्य चातुल्य विस्तारा। पद्म महापद्म तिगिंज केसरी महापुंडरिक पुंडरिका हृदास्तेषामुपरि प्रथमो योजन सहस्रायामस्तदर्थ विष्कम्भो हृदा 10 योजनावगाहात् तन्मध्ये योजनं पुष्करं तद्द्विगुण द्विगुणा हृदा पुष्कराणि च तन्निवासिन्यो देव्या श्री ह्री रति कीर्ति बुद्धि लक्ष्म्या पल्योपम स्थित्या सा सामानिक परिषद काः गंगा सिंधु रोहित रोहितास्या हरिधरी कांता सीता सीतोदा नारी नर कांता सुवर्ण रूप्य कूला रक्ता रक्तोदा सरितस्तन्मध्य गाः द्योर द्योर पूर्वा पूर्व गाः शेषास्त्वा पर गाः 14 नदी सहस्र परिव्रता गंगा संवादयो नद्या भर्ता 26 पंचयोजन सत विस्तार षट्चैकोन विंशति भागा योजना तद्द्विगुण द्विगुण विस्तार वर्षधर वर्षा विदेहांता उत्तरा दक्षिण तुल्य वर्तैरावतयोर्वृद्धि हिरासौ षट् समयाभ्याम मुत्सर्पिण्यौ सर्पिणेभ्यां ताभ्यामपरा भूम्यवस्थिता 1 2 3 पल्योपम स्थित्या सा सामानिक 1 2 3 पल्योपम स्थित्यो हेमवतक हारी वर्षक देव कुरव काहा तथोत्तरा विदेहेषु शंखे काला भरतश विष्कम्बो जम्बू दीपश नवति शतभागा द्विर्धातकी खंडे पुष्करार्धिचा प्रांग मानुषोत्तरान मनुष्य आर्यमलेक्षाश्च भरतश भरतैरावत विदेह कर्म भूमियो नेत्र देव कुरुत्तर कुरुभ्य निरस्थिति पारावरे त्रिपल्योपमांतर मूर्ते तिर्यग योनि जानाम च इति तत्वार सूत्रे तृतीय अध्याय नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे तृतीय अध्याय अर्घ्यम निरूपामिति स्वाहा। देवाश्चतुर्निकाया आदितस्त्रिषु पीतान्तलेश्या दशाष्ट पंचद्वादश विकल्पा कल्पपन्न पर्यंता इंद्र सामानिक त्रायस्त्रिंश पारी सदात्म रक्ष लोकपालानिक प्रकीर्ण काव्यो किल विशिकाश्चैक्षा त्रायस्त्रिंश लोकपाल वर्जया व्यंतर ज्योतिष काहा पूर्वयोर द्विंद्रा काय प्रविचारा आ ऐशानात् शेषा स्पर्श रूप शब्द मना प्रविचारा परे प्रविचारा भवन वासिनो सुर नाग विद्युत सुपर्णाग्नि वातस्तनितो दधि द्वीप्तिक कुमारा व्यंतरा किन्नर किम पुरुष महोरग गंधर्व यक्ष राक्षस भूत पिशाचा ज्योतिष कहा सूर्य चंद्रमशौ ग्रह नक्षत्र प्रकीर्णक तारकाश मेरु प्रदक्षिणा नित्य गत्यो नृत्य रोके तत्कृता काल विभागा बहिरवस्थिता वैमानिका कल्पोपन्ना कल्पातीता उपरि उपरि सौधर्मैशान सानत कुमार महेंद्र ब्रह्म ब्रह्मोत्तर लांतव कापिष्ट शुक्र महाशुक्र सतार सहस्रारे स्वानत प्राणतयोरारणाच्युतयोर्नवषु ग्रैविकेषु विजय वैजयंत जयंता पराजितेषु सर्वार्थ सिद्धौ च स्थिति प्रभाव सुख द्युतिलेश्य विशद्वीन्द्रिया वदि विषय तोदिकाः गति शरीर परिग्रहाभिमानतु ही न पीत पद्म शुक्ल द्वित्रिशेषेषु प्राग्रैविकेभ्यः कल्पा ब्रह्मलोकालय लौकांतिका सारस्वतादित्य वहन निरुण गर्द तुय तुषिता व्यावादा रिष्टाश विजयादिषु द्विचर्मा औपादिक मनुष्येभ्य शेषास्त्रयज्ञोन्या स्थितिरसुरनाग सुपर्ण द्वीप शेषाणां सागरूपं त्रिपल्योपमार्धहीनमता सौधर्मैशान्यो सागरूपमे अधिके सानत कुमार महेंद्रियो शब्द त्रिशब्द नवैकादश त्रयोदश पंचदश अभिरधिकानि तु आरणाच्युता दूर्ध में कैकेन नवषु ग्रैविकेषु विजयादिषु सर्वार्थ सिद्धौ च अपरापल्योपम अधिकं परता परता पूर्व पूर्वानंतरा नारकाणां च द्वितीयादिषु 10 वर्ष सहस्राणि प्रथमायां भवनेषु च अभ्यन्तराणां च परापल्योपम अधिकं ज्योतिष्काणां च तदष्ट भागो परा लौकांतिका नाम अष्टौ सागरोपमाणि सर्वेषाम् इति तत्वार सूत्रे चतुर्थ अध्याय नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे चतुर्थ अध्याय अर्घ्यम निरूपामिति स्वाहा। अजीव काया धर्माधर्माकाश पुद्गला द्रव्याणि जीवाश नित्यवस्थितानि रूपाणि रूपणा पुद्गला आकाशादिक द्रव्याणि निष्क्रियाणि च असंख्या प्रदेशा धर्माधर्मैक जीवानाम् आकाशस्यानन्ता संख्या संख्याश पुद्गलानां नाडो लोकाकाशे वगाः धर्माधर्मयो कृत्सने एक प्रदेशादिषु भाज्य पुद्गलानाम् असंख्ये भागादिषु जीवानां प्रदेश समार विसर्पाभ्यां प्रदिवत् गति स्थित्युपग्रहौ धर्माधर्मयो रूपकारा आकाशस्यावगाः धर्मा शरीर वांग मना प्राणापाना पुद्गलानां नाडो सुख दुख जीवित मरणोपग्रहाश परस्परोपग्रहो जीवानां वर्तना परिणाम क्रिया परत्व परत्वेचा कालश स्पर्श रस बंध वर्ण वंता पुद्गला शब्द बंध सूक्ष्म स्थौल्य संस्थान भेद तमश्छाया तपोद्योद्वंतश अण्वा स्कंधाश भेद संगते उत्पद्यन्ते भेदादणु भेद संगताभ्यां चाक्षुषा सर्वद्रव्यलक्षणम् उत्पाद व्यय द्रव्ययुक्तं सत् तद्भाव वयं नित्यम् अर्पितानर्पित सिद्धि स्निग्ध रुक्षत्वाद् बन्धः न जगन्न गुणानां गुण साम्ये सादृशानां दुदिकादिगुणानां तु बन्धेदिकौ पारिणामिकौ च गुणपर्यायवत् द्रव्यं कालस्य स्वनन्त समया। तद्भाव द्रव्याश्रय निर्गुणा गुण तद्भाव परिणाम इति तत्त्वासूत्रे पंचमो अध्याय। नमो नमः। आचार्य उमा विरचित तत्वार सूत्रे पंचम अध्याय अर्घ्यम निरूपयामिति स्वाहा। कायवांग मना कर्म योगा सा आश्रभा शुभा पुण्यस्य शुभा पापस्य सा कषाय कषायो सांपरायिकेर्य पथ्यो इंद्रिय कषाय व्रत क्रिया पंच चतु पंच पंच विंशति संख्या पूर्वस्य भेदा तीव्रमंद ज्ञाता ज्ञात भावाधिकरण वीर्य विशेषेभ्यस्तद विशेषा अधिकरणम जीवा जीवा आद्यम संरंभ समारंभारंभ योग कृत कारितानुमत कषाय विशेषैस्त्रिस्त्रिस्त्रिश्चतुश्चैक्षा निर्वर्तना निक्षेप संयोग निसर्गा द्विचतुर्द्वित्रिभेद परम तत्प्रदोष निन्नव मत्सर्यांतराय साधनोपघाता ज्ञान दर्शनावरणयो दुख शोक तापक निंदनवत परिदेव नान्यात्म परोवस्थानान्य सद्विद्यस भूत अनुकंपादान सराग संयमादि योगा शांति सोचमिति सद्विद्यस केवली श्रुत संग धर्म देवा वर्णवादो दर्शन मोहस्य कषायोदया तीव्र परिणामस्य चारित्र मोहस्य भयवारंभ परिग्रहत्वं नारकस्यायुषा मायात्रयज्ञोन्यस्य अल्पारंभ परिग्रहत्वं मानुषस्य स्वभावमार्द्वं च निशीलव्रतत्वं च सर्वेषां सराग संयम संयमा सीमा काम नजरा बाल तपांसि दैवस्य सम्यक्त्वं च योग वक्रता विषम वादनं च शुभस्य नाम्ना तद्विपरीतं शुभस्य दर्शन विशुद्धिर्विनय संपन्नता शील व्रते स्वनति चारु भीक्षण ज्ञान उपयोग संवेग शक्ति तस्त्याग तपसी साधु समाधर वैया व्रत करण मर्हदाचार बहुश्रुत प्रवचन भक्तिरावश्यका परिहाणिर्मार्ग प्रभावना प्रवचन वत्सलत्वमिति तीर्थकृत्वस्य परात्म निंदा प्रशंसे सा दशद्गुणोच्छादनोद्भावने च नीचैर्गोत्रस्य तद्विपर्यो नीचैर्वृत्त्यनुच्छेकौ चूत्रस्य विघ्नीकरण मंत्रायस्य इति तत्त्वासूत्रे षष्ठो अध्याय। नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे षष्ठम अध्याय अर्घ्यम निरूपयामिति स्वाहा। हिंसानत स्तेया ब्रह्म परिग्रहेभ्यो विरतिर्वृतम देश सर्व तोड़ुमैति तत्स्थैर्यार्थम भावना पंच पंच वांग मनोगुप्तिरिया दान निक्षेपण समित्या लोकितपान भोजनानि पंच क्रोध लोभ भीरुत्व हास प्रत्याख्यानान्यनुवीचि भाषणं च पंच शून्यगार विमोचितावास परोपरोधकरण भैक्ष शुद्धि सधर्मा विषम वादा पंच स्त्री राग कथा श्रवर्तन मनोहरांग निरीक्षण पूर्वरतानुस्मरण ब्रश्रेष्ठ रस स्व शरीर संस्कार त्यागा पंच मनोज्ञ मनोज्ञेन्द्रिय विषय राग द्वेष वर्जनानि पंच हिंसा दिश विहा मुत्रापाया वद दर्शनम दुख में विवाह मैत्री प्रमोद कारुण्य माध्यस्थ्यानि च सत्व गुणादिक क्लिश्य मानवन्येषु जगत काय स्वभाव हुआ संवेग वैराग्यार्थम प्रमत्त योगात् प्राण व्यप्रोपणम हिंसा अजध विधान मनृतम अदत्ता दानं स्तेयम मैथुन्म ब्रह्मूर्छा परिग्रह निशल्यो व्रति अगार्यन गारश अणुव्रतो गारी दिग्देशानर्थ दंड वीरति सामायिक प्रोष दोपवासोपभोग परिभोग परिमाणातिथि संविभाग व्रत संपन्नश्च मारणांतिकीं संलेखनां जोषिता शंका विचिकित्सान् दृष्टि प्रशंसा संस्तुवा सम्यक दृष्टि रतिचारा व्रतशीलेषु पंच पंच यथाक्रमं बंद बदच्छेदादि भारारोपणान् पान निरोधा मिथ्योपदेश रहो व्याख्यान कूटलेख क्रिया न्याशापहार शाकार मंत्र भेदा स्तेन प्रयुक्तदा हृतादान विरुद्ध राजातिक्रम हीनादिक मानोन्मद प्रतिरूपक व्यवहारा पर विवाह करणे त्वरिका परिग्रहिता परिग्रहिता गमनानंग क्रीड़ा काम तीव्र विनिवेशा चित्र वास्तु हिरण्य सुवर्ण धन दान दासी कुप्य भांड प्रमाणातिक्रमा ऊर्ध्वाधस्त्र्यग व्यतिक्रम क्षेत्र वृद्धि स्मृति अंतराधानानि आनयन प्रेष प्रयोग शब्द रूपानुपात पुद्गल छेपा कंदर्प कौत कुछ मोख हरया समीक्षादि कर्णोपभोग परिभोगा नर्थ क्यानि योग दुष्प्रणिधाना नादर स्मृति अनुपस्थानानि सचित संबंध अप्रत्यवेक्षिता प्रमाजितोत्सर्गादान संस्त्रोपक्रमणानादर स्मृति अनुपस्थानानि सचित संबंध सम्मिश्रा भीशब्दुपक्वाहारा सचित निक्षेपा पिधान पर व्यपदेश मात्सर्य कालातिक्रम क्रमा जीवित मरणाशंसा मित्रानुराग सुखानुबंध निदानानि अनुग्रहार्थम स्वस्याति सर्गोदानम विधि द्रव्य दात्री पात्र विशेषात् तद विशेषा इति तत्वार सूत्रे मोक्ष शास्त्रे सप्तमो अध्याय। नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे सप्तम अध्याय अर्घ्यम निरूपयामिति स्वाहा। मिथ्या दर्शना वीरति प्रमाद कषाय योगा बंध हेतवा सा कषाय त्वा जीव कर्मणो योग्यान पुद्गला ना दत्ते सा बंधा प्रकृति स्थिति अनुभव प्रदेशास्तद विद्या आद्यो ज्ञान दर्शनावरण वेदनी मोहिनी यायुर्नाम गोत्रांचतराया पंच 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 नव द्वयष्टा विंशति चतुर्द्वि चत्वारिंशत् द्वि पंच भेद यथाक्रमं मति श्रुतावधि मनापर्याय केवलानां चक्षुर चक्षुरवधि केवलानां निद्रा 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 प्रचला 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 स्त्यान हृदयश साध सद्विद्ये दर्शन चारित्र मोहिनीय कषाय कषाय वेदनी आख्या स्त्री द्वि नव षोडश विद्या। भेदा सम्यक् मिथ्यात्व तदुभयान कषाय कषाय हास रत्य रति शोक भय जुगुप्सा स्त्री पुण्य पुंसक वेद अनंतानुबंध प्रत्याख्यान प्रत्याख्यान संज्वलन विकल्पाश्चैक्षा क्रोध मान माया लोभा नारकदैरज्ञोन्मानुष दैवानी गति जाति शरीरांगोपांग निर्माण बंधन संघात संस्थान शयनन स्पर्श रस वर्णानुपूर्व गुरु लघु घात पर घाता तपोद्योत दोचवास विहायो गतया प्रत्येक शरीर त्रस शुभक सुष्वर शुभ सूक्ष्म परे आति स्थिरादे यशा कीर्ति क्षेत्राणि तीर्थकरत्वं च उच्चैर्नीचैश्च दान लाभ भोग भोग वीर्याणाम आदितस्तृष्णा मंत्राय त्रिंशत् सागरूपं कोटि कोट्या परा स्थिति सप्ततिर्मोहिनीय विंशतिर्नाम गोत्र्यो त्रयस्त्रिंशत् सागरोपमान्यायुषा आपरा द्वादश मुहूर्ता वेदनीयश्च नाम गोत्र्यो रष्टौ शेषाणां मन्तर्मुहूर्ता विपाकोऽनुभवा सा यथानां ततश्च निर्जरा नाम प्रत्यय सर्वतो योग विशेषात् सूक्ष्मैक क्षेत्रावगा स्थिता सर्वात्म प्रदेशे स्वानन्तानन्त प्रदेशा सद्वेद्य शुभायोर्नाम गोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वासूत्रे अष्टमो अध्याय। नमो नमः। आचार्य मां स्वामी विरचित तत्वार सूत्रे अष्टम अध्याय अर्घ्यम निरूपयामिति स्वाहा। आश्रम निरोधा संवरा सा गुप्ति समिति धर्मानुप्रेक्षा परिचय जय चारित्रै तपसा निर्जरा चा सम्यक योग निग्रहो गुप्ति ईर्या भाषैषिणादान निक्षेपोत्सर्गा समित्या उत्तम क्षमा मार्दवार्जौ शौच सत्य संयम तपस्त्याग किंचन ब्रह्मचर्याणि धर्म अनित्य शरण संसारैकत्वा संवर निर्जरा लोक बोधि दुर्लभ सुच्च आश्रव संवर निर्जरा लोक बोधि दुर्लभ धर्म स्वाख्या तत्वानुचिंतन मनुप्रेक्षा मार्गाचवन निर्जरार्थं परिषोडव्य परिशः क्षुत्पिपाशा शीतोष्ण दंश मशक नाग्न्या रति स्त्रीचर्या निषद्या शय्या क्रोश वद याचना लाभ रोग तृण स्पर्श मल सत्कार पुरस्कार प्रज्ञा ज्ञान दर्शनानि सूक्ष्म सांपराय छदमस्त वीतराग्योश्चतुर्दश एकादश जिने बादर सांपराय सर्वे ज्ञानावर्णे प्रज्ञा ज्ञान दर्शन मोहांतरायोरा दर्शना लाभौ चारित्र मोहे नाग्न्या रति स्त्री निषद्या क्रोश याचना सत्कार पुरस्कारा वेदनीय शेषा एकादयो भाज्या युगपदे कस्मिन्नैकोनविंशते सामायिकच्छेदोपस्थापना परिहार विशुद्धि सूक्ष्म सांपरा यथाख्यात मिति चारित्रम् अंशना मोदर वृत्ति परिसंख्यान रस परित्याग विविक्त शय्यासन काय क्लेशा वायम तप प्रायश्चित विनय वैयव्रत स्वाध्याय व्युत्सर्ग ध्यान नियुक्तरम नव चतुर्दश पंचद्वि भेद यथाक्रमं प्राग ध्यानात् आलोचना प्रतिक्रमण तदुभय विवेक व्युत्सर्ग तपश्छेद परिहारोपस्थापना ज्ञान दर्शन चारित्रोपचारा आचार्योपाध्याय तपस्वी क्षैक्ष ग्लान गण कुल संग साधु मनोज्ञानाम वाचना प्रक्षणानुप्रेक्षामनाय धर्मोपदेशा वायाव्यंतरोपाद्यो उत्तम सनन सैकाग्र चिंता निरोधो ध्यान मांतर मुहूर्तात् आर्त रौद्र धर्म शुक्लानि परे मोक्ष हेतु आर्तमा मनोज्ञ संप्रयोग तद विप्रयोगा स्मृति समन्वहारा विपरीतम मनोज्ञ वेदनायाश निदानं च तदविरत देश विरत प्रमत्त सहितानां हिंसादिश विहामुत्रापायवद दर्शनम हिंसा विषय संरक्षणेभ्यो रौद्रमविरत देश विरत्यो आज्ञापाय विपाक संस्थान विचय धर्म्यम शुक्ले चादे पूर्व विदा परे केवलिनः पृथक्तैकत्व वितर्क सूक्ष्म क्रिया प्रतिपाति व्युपरत क्रिया निवर्तिनी त्रेक योग का योगा योगानाम एकाश्रय सा वितर्क विचार्य पूर्वे अविचारम द्वितीयं वितर्काश्रुतम विचारोर्थ व्यंजन योग संक्रांति सम्यक दृष्टि श्रावक वृत अनंत वियोजक दर्शन मोह छपकोप शमकोप शांत मोह छपक क्षीण मोह जिना क्रमश शंखे गुण निर्जरा पुलाक व कुश कुशील निर्ग्रंथ स्नात का निर्ग्रंथा संयम श्रुत प्रतिसेवना तीर्थ लिंग लेश्योपाद स्थान विकल्पता साध्य इति तत्वार सूत्रे नमो अध्याय। नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे नमो अध्याय अर्घ्यम निरूपयामिति स्वाहा। मोह छयाज ज्ञान दर्शना वर्णांतराय छयाच केवलम बंध हेत भाव निर्जराभ्याम कृत्स्न कर्म विप्रमोक्षो मोक्षा औपशमे कावधि भव्यत्वानां च अन्यत्र केवल सम्यक् ज्ञान दर्शन सिद्धतेभ्य तदनंतर मूर्ध्वं गच्छत्या लोकांतात् पूर्वप्रयोगादसंगत्वात् बंधच्छेदात् तथा गति परिणामाच्च आवित कुलाल चक्रवद व्यपगत लेपालाभु वदे रण बीज वद अग्नि शिखावच्च धर्मास्तिकाया भावात् क्षेत्र काल गति लिंग तीर्थ चारित्र प्रत्येक बुद्ध बोधित ज्ञानावगाहनांतर संख्याल बहुत्वता साध्या इति मोक्ष शास्त्रे दशमो अध्याय। नमो नमः। आचार्य उमा स्वामी विरचित तत्वार सूत्रे दशमो अध्याय अर्घ्यम निरूपयामिति स्वाहा। अक्षर मातृपदस्वरहीनं व्यंजन। संधि विवर्जित रेफा साधुभिरत्र मम क्षमितव्यं को न विमुहति शास्त्र समुद्रे रसध्याय परिच्छिन्ने तत्त्वार्थे पठिते सति फलं स्यादुपवासस्य भाषितं मुनिपुङ्गवै तत्त्वार्थसूत्रकर्तारं गिद्धप्रक्षोपलक्षितं वन्दे गुणीन्द्रसञ्जात मुमा स्वामी मुनीश्वरं मुमा स्वामी मुनीश्वरम्। जय बोल दो भैया। बोलिए श्री 1008 महावीर भगवान की जय। आचार्य श्री 108 स्वामी महाराज आचार्य श्री उमा स्वामी मुनिराज की जय। मुनि श्री आचार्य श्री 1008 विद्यासागर जी महाराज की जय। परम पूज्य आरिका परम पूज्य आरिका माँ श्री 105 अनंतमती माता जी की जय। आरिका संघ की जय। अब बजाओ इसकी ताली बजाओ। चलिए, छोटे से बालक ने एक मिनट बहुत स्पष्ट आवाज में पुस्तक के माते ही। और अच्छा बेटा नाम तो बताओ अपना क्या है? रचित जैन। रचित, इनके माता पिता? इवेंट क्या रचित बात है। भैया। अरे रचित, अरे वाह भैया वाह। माता जी हमें तो ऐसा लग रहा है कि इनके सामने तो हम पैदा ही नहीं हुए अभी। इतना ज्ञान इन लोगों को कहाँ से आप इतनी प्रतिभा निकाल रही हैं, ये मेरी समझ में नहीं आ रहा है। जिन पे हाथ रख देते हैं वो ही सरस्वती पुत्र बन जाते हैं। लौकांतिक देव जैसे उसने पाठ किया ना, अब मुनिराज बनना है। चलिए, बहुत बहुत अनुमोदना। और ऐसे बच्चों के लिए तो मैं क्या कहूँ। हमारे अक्षय भाई आए क्या? रचित भैया पिछली बार जो बेटी ने, छोटी सी बेटी ने तत्वार्थ सूत्र का वाचन किया था, मैं बच्चों पर प्रभाव बताऊंगा आपको।